हरिः ॐ यं ब्रह्मा वरुणेन्द्र रुद्रमरुतस्तनवन्ति दिव्यैस्तवैर्वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तन्न विदुःसुरासुरगणाः देवाय तस्मै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायंकाले ध्यानं समर्पयामि अध चरणकमले चन्दनं त्वाङ्गन्धर्वा अघनोस्त्वामिन्द्र स्वां बृहस्पतिः त्वामोघधे सोमो राजा विद्वान् क्षमाधमुच्यत। चन्दनं समर्पयामि चन्दनस्योपरि अक्षतां समर्पयामि अहिरिव भोगये वर्जे देवाहुञ्जाया हितिं परिबाधमानः। हस्तघ्नोऽभ्यशवाभ्ययुना निवृत्वान् पुमान् पुमाग्युसंपरिपातु विषवताः। सकल सौभाग्य मांगलिक द्रव्याणि समर्पयामि अबीरं गुलालं समर्पयामि अथ ऋतुकालोदभव पुष्पं। हरिः ॐ माल्यादीनि सुगन्धेनि मालत्यादीनि वय प्रभो मयार्दानि पूजार्थं पुष्पाणि प्रतिगृह्यताः। ऋतुकालोदभव चरणकमले पुष्पं समर्पयामि सद्गुरु साईनाथ देवताभ्यो नमः। सायंकाले नैवेद्यार्थे उपहार नैवेद्यं निवेदयामि।